ती तमेव पुरुषं प्रपद्ये वंशो जीवलोके जीवभूत सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि वर्तते शरीरं यद्वाप्नोति यच्चाप्त्रावतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च कर्षणं ग्राह्यमेतत् कानिष्ठाय वनिष्ठाय विषयानुपसेवते पुत्रान् संस्थितं वापि भुञ्जानं वा गुणान्वितं विरूढाणामुपश्यन्ति यतन्तो यज्ञश्चैनं पश्यन्त्यात्मनिवर्तितं यतन्तो विप्रात्मानो नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगद्भासयते किलं यश्चन्द्रमसि यश्चाग्नो तत्तेजो विद्धिमामकम् रामाविषे च भूतानि धारयामि मोजसा पुष्णामि तप्स्यति सर्वा सोमो भूत्वा रसात्मकः